व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुपट्टलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य तत्रापि उभे अभ्यस्तम् इति सूत्रस्य व्याख्यानं चलति। पूर्वदिने उभे अभ्यस्तम् इति सूत्रे विचारः सञ्जातः यत् अभ्यस्त संज्ञा विषये सहग्रहणस्यापि आवश्यकता वर्तते, अन्यथा एकैकस्य अभ्यस्त संज्ञा स्यात्। तद्विषये अनेके दोषाः अपि दत्ताः, तेषां समाधानमपि तत्र विहितं। तत्र सहग्रहणस्य विषये तत्र कथितवान् भाष्यकारः, तत्र सहग्रहणस्य आवश्यकता नास्ति, अपि संपूर्णस्य तत्र समुदायस्य ग्रहणं भवति अभ्यस्तसंज्ञा विषये। एवं रूपेण अत्र तादृशः विचारः सञ्जातः। भाष्यकारः कथयति न कर्तव्यं विग्रहणं क्रियते तत्सहार्थं विवक्ष्यते अस्ति। एवं रूपेण अत्र विचारः सञ्जातः। अत्र एकः प्रश्नः उदेति यत् एकादेशे अत्र प्रश्नः भवति यत् एवं अपि वर्तते यत्र जुस् आदेशः भवति तदभ्यस्तात् इति आत्मनेपदेषु तत्र जुष आदेशः प्राप्नोति। एवं अत्र जुस विषये विचारः सञ्जातः। यतोहि यदा झि इति भवति प्रत्ययः तत्र उभयस्य प्राप्तिर्भवति। कुत्रचित् अन्त इत्यझोन्ता इति सूत्रेण अन्तादेशस्य प्राप्तिः वर्तते, अथ च जुषादेशस्य प्राप्तिर्वर्तते। तत्र किं करणीयम्? एतद्विषये चिन्तितं वर्तते यत् यत्र जुसभावः भवति तत्र अन्ति इति आदेशार्थात् अन्तिभावः जुसभावेन बाध्यते। तदा उच्यते अत्र जुसभावः अत्र न स्यात्, यतोहि शप प्रत्ययस्य तत्र व्यवहितत्वं स्यात् इति कश्चन कथितवान्। तदा तेन उक्तम् एकादेशे कृते अत्र व्यवधानं न भवति। एकादेशः पूर्वविधौ स्थानवात् भवति तर्हि व्यवधानमेव इति पुनः कश्चन कथितवान्। तद्विषये भाष्यकारः समादधाति किं पुनः कारणं निमित्तवान् अन्तिः एकादेशं तावत् प्रतीक्षते न पुनस्तावत्तेव निमित्तम् अस्ति इति अन्तिभावेन भवितव्यम्। अर्थात् अत्र निमित्तवात् अन्तिः एकादेशं तावत् किं प्रतीक्षते न पुनस्तावत्तेव निमित्तम् अस्ति इति अन्तिभावेन भवितव्यम्। अन्तिभावः एव स्यात्। एवं तत्र तादृशः विचारः सञ्जातः।
तदा उच्यतम इहापि तर्हि तावत्तेव निमित्तम अस्ति इति अंतिभावः स्यात् अनेनिजुः पर्यवेविषु अत्र जुस् भावस्य प्राप्तिर्भवति अथ च अंतिभावस्य प्राप्तिः भवति। तो अत्र वस्तुतः जुस् भवति तेन अनेनिजुः पर्यवेविषुः इति भवति, किन्तु अत्र अंतिभावस्य इति उक्तवान् कश्चन। तदा भाष्यकारः कथयति अस्तु अंतिभावे कृते भवतु नाम अंतिभावः भवतु नाम, किन्तु स्थाने भावात् अन्ति इत्यत्र झी बुद्धिमादाय अत्र जुष भावः भवितुम् अर्हति। अंतिभावे कृते स्थाने भावात् झी ग्रहणात् जुष भावः भविष्यति। एवं रूपेण अंतिकृतेपि जुष भावस्य प्रवृत्ति भवितुम् अर्हति। तेन अनेनिजुः पर्यवेविषुः इति प्रयोगाः सिद्धाः स्युः इति कथितवान्। अधुना अथवा इत्यनेन किंचित अन्यत् उपस्थापयति। सः कथयति यद्यपि निमित्तवान् अन्तिः अयम् तस्य जुस् भावः अपवादः वर्तते। निमित्तवान् अन्ति अर्थात् झोन्तः केवलं झ एव वाञ्छति, अत्र झकारस्य अन्तादेशः भवति एव रूपेण। अथवा यद्यपि निमित्तवान् अन्तिः अयम् तस्य जुस् भावः अपवादः भवति, अर्थात् सर्वत्र अंतिभावः प्राप्नोति निरवकाशः विधिः अपवादः इति कृत्वा जुष भावः अंतिभावं प्रवाद्य प्रवर्तते। तेन अनेनिजुः पर्यवेविषु इत्यादि प्रयोगाः सिद्ध्यन्ति। कथमिति चेत् तत्र कारणं वर्तते, का परिभाषा वर्तते। पूर्वं हि अपवादाः अभिनिविशन्ते पश्चात् उत्सर्गः। पूर्व अपवादशास्त्रस्य प्रवृत्तिः भवति, अनन्तरम् उत्सर्गशास्त्रस्य। तात्पर्यम् अंतिभावः अपि प्राप्नोति, जुष भावः अपि प्राप्नोति। जुष भावः अत्र अपवादशास्त्रं वर्तते, अथ च अंतिभावः उत्सर्गशास्त्रं वर्तते। यदा अत्र जुषभावस्य प्रवृत्तिर्भवति तदा अंतिभावः तत्र निवृत्तः भवति, अर्थात् अत्र पूर्वं हि अपवादाः विनिविशन्ते इत्यस्य नियमस्य सत्त्वात्। एवम् अत्र तावत् उत्सर्गशास्त्रम् अंतिभावं प्रबाद्यते जुस् भावस्य बाधत्वेन प्रवृत्तिः भवितुम् अर्हति। अपि च अपरः यः पक्षः वर्तते, प्रकल्पचापवाद विधि उत्सर्गः प्रवर्तते इति नियमस्य सत्त्वात् अत्र यतो हि अत्र अयं तत्र प्रयोगः वर्तते अपवादशास्त्रस्य इति कृत्वा अपवादशास्त्र विषयं प्रकल्प्य, प्रकल्प नाम परित्यज्य उत्सर्गशास्त्रस्य प्रवृत्तिर्भवति। अतः अत्र उत्सर्गशास्त्रस्य अंतिभावस्य प्रवृत्तिरेव न स्यात्। प्रकल्पचापवाद विषयम् उत्सर्गः प्रवर्तते, न तावत् अस्य कदाचित् अपि अंतिभावः भवति, अपवादं जुस् भावं प्रतीक्षते इत्यर्थः। यदा जुस् भावः न स्यात् तदैव अंतिभावः भवितुम् अर्हति इति तात्पर्यं वर्तते। एवम् अयं विचारः सञ्जातः। अग्रेपि तावत् संकते न खल्वपि कदाचित् अभ्यस्तानां गेश्चानन्तर्यं सर्वत्र विकरणैर्यझेश्चान्तर्यं सर्वत्र विकरणैर्व्यवधानम्। अत्र धातुः विहितः यः झि घटकः झकारः, यः झ घटकः झकारः, तत्र आनन्तर्यं भवति वा न भवति। यतो धातुः इत्यर्धातुर्विहितः यः झि तस्य बस झस्य अन्तादेशः भवति इति तात्पर्यं सूत्रस्य। किन्तु यत्र अभ्यस्त संज्ञा वर्तते, अर्थात् द्वित्वं वर्तते, अभ्यस्त संज्ञा वर्तते, तस्मिन् स्थले अव्यवहितं झि इत्यस्य अभावः वर्तते मध्ये, यतो हि एकस्य अपरस्यापि तत्र व्यवधानं भवति। न खल्वपि अभ्यस्तानां गेः झेश्चार्चनं सर्वत्र विकरणैर्व्यवधानं, विकरणस्य व्यवधानं सर्वत्र भवति। तेन अवश्यं विकरणनाशः प्रतीक्षः। अतः अत्र विकरणनाशः प्रतीक्षा, अर्थात् विकरणस्य यदा अभावः तदा तत्र कार्यं भवति। यदा शप् भवति तो शपः यदा लुक् भवति अथवा श्लू इत्यनेन तस्य लोपः भवति, तदा विकरणस्य अभावस्य सत्त्वात् अत्र
झी इत्यस्य स्थाने झी घटकस्य झकारस्य स्थाने अत्र झोन्ता इति झ आदेशः भवति, अन्तादेशः भवति। अतएव अत्र कथयति तेन अवश्यं विकरणनाशः प्रतीक्षः क्वचित् लुका क्वचित् श्लूना क्वचित् एकदेशेन क्वचित् एकादेशेनापि भवति। अतः तत्र कश्चन दोषः इति तत्र प्रतिपादयति भास्करः। स यथैव श्लू लुकौ प्रतीक्षते तथा एकादशमपि प्रतीक्षते। यदा अत्र झी घटकस्य झकारस्य स्थाने अन्तादेशः झोन्त इत्यनेन सूत्रेण सम्प्राप्तः तथा श्लू शपः श्लू प्रतीक्षते लुक् प्रतीक्षते लुकं प्रतीक्षते श्लू प्रतीक्षते तथैव एकादशमपि प्रतीक्षते। एकादेशे सति व्यवधानाभावात् तत्र झोन्तादेशः प्रवर्तते इति तात्पर्यम्। एतत् विषये उच्यते एवं तर्हि इदम् इह व्यपदेशं यत् आचार्यः न व्यपदिशति, अर्थात व्यपदेशं व्यवहार्यम् इत्यर्थः। अत्र इदम् इह व्यपदेशं व्यवहार्यं किम् तर्हि इदम् इह व्यपदेशं सत् आचार्यो न व्यपदिशति। अत्र यथा तत्र विचारः सञ्जातः वर्तते तस्मिन् विषये पुनः आचार्यः तद् भिन्नं किमपि न वक्ति इत्यर्थः। सत् आचार्यो न व्यपदिशति किम् स्थानिवत् भावं किं न व्यपदिशति किं न व्यवहरति स्थानिभावं न व्यवहरति। स्थानिवत् भावात् व्यवधानं यतो हि स्थानिभावः स्यात् तर्हि व्यवधानं स्यात्। यदा व्यवधानं स्यात् तदा झोन्तः इति अन्तादेशः न स्यात्, व्यवधानात् न भविष्यति। अत्र पुनः विचार्यति पूर्वविधौ स्थानिभावः न चायं पूर्वस्य विधि, अर्थात स्थानिभावः अत्र यः भवति सः स्थानिबद्धादेशो नल विधौ सूत्रेण न भवति, अपि तु अचः प्रश्न पूर्वविधौ इति भवति। पूर्वविधौ स्थानिभावः भवति न चायं पूर्वस्य विधि, तर्हि कथम् अत्र स्यात्? उच्यते पूर्वविधि इत्यस्य न केवलं पूर्वस्य विधि पूर्वविधि इत्येव तात्पर्यम्, अतु पूर्वस्माद् विधि पूर्वविधि इत्यपि तात्पर्यम्। तत् एतत् असति प्रयोजने उभे ग्रहणं सहार्थं विज्ञास्यते। तदेतत् असति प्रयोजन अर्थात यदा किमपि प्रयोजनं नास्ति तदा उभे ग्रहणं सहार्थं विज्ञायते विज्ञास्यते अर्थात संपूर्णस्य स्थाने अयम् आदेशः प्रवर्तते इत्यर्थः। अर्थात अभ्यस्त इति संज्ञा तत्र द्वयोः द्वित्व संप्राप्तयोः वर्णयोः पदयोर्वा भवति इत्यर्थः इति बोधते। अतएव तदेतत् असति प्रयोजने उभे ग्रहणं सहार्थं विज्ञास्यते। एवं अत्र भाष्यकारः अत्र कथितवान् उभे ग्रहणम् इति विषयेपि कैयटः अपि कथयति सह भावः उपसर्जनात् उपसर्जन द्वित्व उभ शब्दस्यार्थ इति भावः उभे ग्रहणम् सहभावः सहभावोपसर्जन द्वित्वम् उभ शब्दस्य सहभावोपसर्जन द्वित्वम् उभ शब्दस्य अर्थः इति वदति। द्वे इत्यस्य अनुवृत्तात् निरुक्तस्य अभत्संज्ञायां लब्धायाम् उभे ग्रहणं सहभूतयोः एकाभ्यस्त संज्ञार्थम् इति कैयटः प्रतिपादयति। एवमेव यदा अत्र धातुः वर्तते अप्लि धातुः या एवं अत्र यथा पूर्वम् अत्र विचारः सञ्जातः इदं तर्हि प्रयोजनं यत्र उभे शब्द रूपे श्रूयेते तत्र अभ्यसंज्ञे यथा स्यात् ये मा भूत् ईप्सन्ति ईप्सन्ति इति ईप्सन् ईप्सन् ऐर्त्सन् ऐप्सन् यतो हि अत्र किमस्ति अत्र द्विवचने सति अकृतेव यत्वाभ्यासलोपे अंतरंगत्वात् उभयोः प्रत्येकं प्रवृत्ता अभ्यास संज्ञा कृते अभ्यासलोपे परस्य निवर्तेत उभे ग्रहणेन तु निरस्यते इति भावः।
एवं रिध धातोः इत्यनेन ईर्ष्यति इति प्रयोगः सिद्ध्यति। एवं अत्र धातोः ईप्सति इति प्रयोगः सिद्ध्यति। कथं? तद् रिध धातोः यदा अत्र सन् प्रत्ययः भवति, अत्र धातोः आप्तृ धातुः यदा सन् प्रत्ययः भवति, तदा अत्र रिध रिध इति द्वित्वे समुदायस्य रिध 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 इति भवति। तत्र सनिवन्तर्ध इति सूत्रेण अत्र अभ्यासस्य ईत्वे रपरे हलादिशेषे अत्र तत्र धकारस्य अत्र ईर्ध स इति भवति। ईर्ध स इत्यवस्थायां धकारस्य चर्तो ईर् इत्यत्र दीर्घे सति सवर्ण दीर्घे सति ईर्ष इति भवति। तेन ईर्षन्ति इति प्रयोगः जायते। एवं आप्तृधातुः अत्र वर्तते। आप्तृधातोः अपि सन् प्रत्यये द्वित्वे आप इति भवति। अत्र सन्नतः इत्यनेन ईत्वे सति ई अत्र भवति ई आप इति। तेन अत्र द्विष्वरणात् परत्वात् अत्र प्रतिविधेः बलवत्वात् आप गृधामीत इति सूत्रेण इत्वं रपरत्वं च भवति। तेन अत्र ईप्सति इति रूपं जायते। तस्यैव ईप्सन्ति इति रूपं। तत्रापि सन् प्रत्यये कृते सति ईर्षन् ईप्सन् इति भवति। एवं लङ् लकारे ऐर्त्सन् ऐप्सन् इति रूपं भवति। तत्र विषये एतत् चिन्तनं वर्तते यत् अत्र कथम अभ्यस्त संज्ञासात् एकस्यैव स्वरूपस्य विद्यमानत्वात् एव रूपेण चिन्तनं कृतं। तद्विषये कैयटः कथयति यत् अत्र पूर्वत्रा सिद्धीयमदिर्वचने इति वचनात् धकारश्चत्वेन तकारे कृते स इति रूपं भवति। अन्ये तु इत्यादिना प्रतिपादयति कैयटः यत् अभ्यासलोपसंयोगेन इत्वम् उच्यमानं द्विर्वचनं प्रतीक्षते इति प्राक् द्विर्वचनं भवति। तच्च यदा पूर्वत्रा सिद्धीयमदिर्वचने इत्येतत् उभौ साभ्यासस्य इति सूत्रारम्भात् अनित्यत्वात् नाश्रीयते इति स इत्यस्य तदाश्रयेण तु स इत्यस्य तथा इत्वाभ्यासलोपौ ईर्ष इति स्थिते लेटि झी अत्र कृते सति अत्र ईप्सन्ति इत्यादि रूपं भवति। यद्भावश्च प्राप्नोति शप् च प्राप्नोति। कृताकृत प्रसंगत्वात् नित्यत्वात् तत्र शप् भवतु। अद्भावस्तु शप् कृते तेन व्यवधानात् न प्राप्नोति इति अनित्यः वर्तते। तथा झोन्ता इत्यन्तादेशश्च प्राप्नोति पूर्वेण सह शप् एकादेशश्च। तत्र वर्णाश्रयत्वात् अन्तरङ्गत्वात् एकादेशः ततो अद्भावः अत्र प्राप्नोति। अथवा शपः प्रागेव परत्वात् अद्भावः प्राप्नोति अदभ्यस्तात् इत्यादि सूत्रेण सोऽपि हि नित्यः शप एकादेशे कृते अन्तवद्भावात् तस्य प्रसंगत्वं भवति। ईर्षन् इत्यत्र शत्रुप्रत्यये कृते शपि च प्राप्नोति इति एकादेशः। तत्र वर्णाश्रयत्वात् अन्तरङ्गत्वात् एकादेशे कृते धातु सार्वधातुकयोर् व्यपवर्गाभावात् शपः अप्राप्तिः भवति। तत्र सार्वधातुक मात्रापेक्षत्वात् शवेव अन्तरङ्गत्वात् पूर्वं भवति। तत्र शब्द परविप्रतिषेधात् परयोः अकारयोः पूर्वम् एकादेशः अनन्तरं पूर्वेण प्रक्रियाश्रयः सिद्धान्तः भविष्यति इत्येवं रूपेण तत्र चिन्तितं वर्तते कैयटग्रन्थे। अत्र अग्रे विचारः भवति सह पदस्य प्रयोजनदान विषये पुनः अत्र आपत्तिः संजायते। उभे अभ्यस्तम इत्यत्र यथा पूर्वोत्थापितम् अभ्यस्तसंज्ञायां सहग्रहणं करणीयम्। तत्रैव पुनः अपि भाष्यग्रन्थः वर्तते तस्य विषये।
कथम कृत्वा एकस्य अभ्यसंज्ञा प्राप्नोति सह ग्रहणाभावे कथम तत्र एकस्यैव अभ्यसंज्ञा प्राप्नोति उभयोः न प्राप्नुयात् उच्यते प्रत्येकं वाक्य परिसमाप्तिः दृष्टा प्रत्येकं वाक्य परिसमाप्तिः भवति तर्हि उदाहरणं किमस्ति प्रत्येकं वाक्यं परिसमाप्तिः भवति यथा अत्र गुणसंज्ञा अदेङ् गुणः अतेङ् च गुणसंज्ञा स्यात् अत्र अतेङ् इति समुदायस्य गुणसंज्ञा न भवति अपितु अतित्यस्य भवति एङ् बोध्यस्य एओ इत्यस्य इत्यस्य ओ इत्यस्य पृथक् पृथक् भवति प्रत्येकं वाक्यपरिसमाप्तिः एवं वृद्धिसंज्ञा विषयेपि तथैव वर्तते वृद्धिरादैच् इति सूत्रेण वृद्धिर्भवति कस्य भवति वृद्धिरादैच् इति समुदायस्य न भवति तत्र आदैच् इति समुदायस्य न भवति अपितु तत्र दीर्घाकारस्य ऐच् प्रत्याहार बोध्ययोः ऐकार औकार इत्यनयोः भवति पृथक् पृथक्तया तो एवं प्रत्येकं वाक्यपरिसमाप्तिः लोके दृश्यते तथैव अभ्यससंज्ञा अपि अत्र समुदायस्य न भविष्यति यत्र द्वित्वं वेतं तथा अत्र पच् इत्यस्य द्वित्वं स्यात् पच् पच् इत्यत्र पच् पच् इति समुदायस्य अभ्यससंज्ञा न भवति प्रत्येकं वाक्यपरिसमाप्तेः सत्त्वात् अतः प्रथमस्यापि पचः अभ्याससंज्ञा द्वितीयस्य पचः अभ्याससंज्ञा इति तात्पर्यं प्राप्नोति तदा उच्यते भवतु नाम प्रत्येकं वाक्परिसमाप्तिः दृष्टा इति भवतः किञ्चित् उदाहरणं वर्तते शास्त्रीयं यद्वस्माकम् अपि तत्र समुदायरूपम् अपि उदाहरणं विद्यते ननु चायम् अपि अस्ति दृष्टान्तः समुदाये वाक्यपरिसमाप्तिः इति दृश्यते लोके तद् यथा गर्गाः शतं दण्ड्यन्ताम् इति वाक्यं वर्तते तत्र राजानः किं कुर्वन्ति राजानः न प्रत्येकं दण्डयन्ति कथमिति चेत् राज्ञां कृते तावत् शतपरिमितं धनम् आवश्यकं वर्तते तत्र एकः गर्गो वा दद्यात् द्वौ गर्गौ वा दद्याताम् अथवा बहवः गर्गाः तत्र दद्युः अत्र एवं वर्तते अतएव अत्र गर्गाः शतं दण्ड्यन्ताम् इत्युक्ते अर्थिनस्य राजानः हिरण्येन भवन्ति न च प्रत्येकं दण्डयन्ति तत्समुदाय अर्थात् गर्गसमुदायः भवति सः शतं दण्डरूपेण राजानं राज्ञे प्रयच्छन्तु इति तात्पर्यं वर्तते तो सति तस्मिन् दृष्टान्ते प्रत्येकं दृष्टान्तं वर्तते समुदायवाक्यपरिसमाप्ति इत्यस्य दृष्टान्तः वर्तते प्रत्येकं वाक्यपरिसमाप्ति इत्यस्यापि दृष्टान्तः वर्तते तो किं करणीयमत्र उच्यते सति एतस्मिन् दृष्टान्ते तत्र यदि प्रत्येकम् इत्युच्यते इहापि सह ग्रहणं करणीयमेव अथ तत्र अन्तरेण प्रत्येकम् इति वचनं प्रत्येकं गुणवृद्धिसंज्ञे भवतः इहापि नार्थः सह ग्रहणेन उच्यते अयि भोः वदन्तु किम आद्गुणः इति अदेङ् गुणः इति सूत्रे वृद्धिरादेच इति सूत्रे प्रत्येकमिति शब्दः तत्र उक्तो वा वर्तते येन प्रत्येकं गुणसंज्ञा भवति प्रत्येकं वृद्धिसंज्ञा भवति तो यदा तत्र प्रत्येकम् इति शब्दाभावादपि तत्र प्रत्येकं गुणवृद्धिसंज्ञे भवतः तथैव अत्रापि सहग्रहणं विनापि अत्र उभयोः अत्र अभ्यसंज्ञा भवितुमर्हति एवं अत्र अभ्यस्तानामादिः इत्यस्य पूर्वापर योः अप्रवृत्त्या वैयर्थ्या च समुदायिके वाक्य परिसमाप्तिः अत्र दृश्यते अतः अत्र द्वित्वभूतस्य तथा भूतसमुदायस्य विग्रहणमत्र भवति व्याख्यानात् इति वक्तव्यम् अतएव अत्र कैयटः उद्योतकारः कथ्यते लक्ष्यानुरोधात् उक्तरीत्या अभ्यस्तानामादिः इत्यस्य
पूर्व परयोः अप्रवृत्त्या वैयर्थाच्चात्र समुदाये वाक्य परिसमाप्ति न्यायः एव आश्रयणीयः इति अत्र नागेशभट्टः अत्र सम्यक्तया व्याख्यातवान्। तो इत्थम् एतत्सूत्रस्य विषये सुष्ठु विचारः समागतः वर्तते। अधुना वयं तत्र जक्षित्यादयः षट् इति सूत्रविषये विचारयामः। एतस्य सूत्रस्य विषये तावत् काशिकाकारः कथयति अभ्यस्तम् इति वर्तते। अर्थात् अत्र उभे अभ्यस्तम् इति यत् सूत्रं वर्तते तस्मात् अभ्यस्तम् इत्यस्य अनुवृत्तिर्भवति। तो जक्षित्यादयः षट् इत्युक्ते जक्ष प्रभृतयः ये षट् धातवः तेषाम् अभ्यस्त संज्ञा भवति। जक्ष इत्ययं धातुः इत्यादयश्चान्ये षट् धातवः आहत्य सप्त धातवः। अतएव अत्र जक्ष इत्यादयः जक्ष इति आदित्यनेन आदयः षट् जक्ष इति आदयः षट् अर्थात जक्ष आदि यह वर्तते तर्हि तत्र जक्ष धातुः तद्भिन्नः अन्ये षट् धातवः आहत्य सप्त धातवः। एवं न केवलं षट् धातवः तत्र षट्सु जक्ष धातोः गणना नास्ति अतः सप्त धातवः भवन्ति ते। केचते षट् धातवः एतद्विषये उच्यते। अत्र काशिकाकारः वदति जक्ष इत्ययं धातुः इत्यादश्चन्ये षट् धातवः भससंज्ञाः भवन्ति सेयं सप्तानां धातूनाम् अभ्यस्त संज्ञा विधीयते इति व्याख्याति। जक्ष धातुः भक्ष भक्षणार्थे हसनार्थे च वर्तते। जक्ष भसन भक्ष हसनयोः इत्यतः प्रभृति वेविंग एवं धातुः एवं जागृ धातुः दरिद्रादुर्गतौ धातुः चकाश्री धातुः शास धातुः एवं एते धातवः तत्र गृह्यन्ते। तो अत्र जक्ष भक्ष हसनयोः इत्यतः प्रभृति वेविंग इति धातु पर्यन्तम् एते धातवः वर्तन्ते। तो वेविंग वेतिना तुल्ये इति तत्र उक्तमस्ति। तेन जक्षति जाग्रति दरिद्रति चकासति शासति। एवं वेविंग इत्यस्य वेव्यते देधिंग इत्यस्य दीध्यते एवं एते प्रयोगाः वर्तन्ते। अभ्यस्तानामादि तेष स्वर प्रयोजनम् एतेषाम् अभ्यस्त संज्ञा विधानं वर्तते। तेन अभ्यस्त संज्ञकानाम् आदिः उदात्तः भवति। दीध्यत इति शतरि व्यत्ययेन संपादिते नाभ्यास्ताच्छतुः इति नुम् प्रतिषेधोऽपि भवति। तेन अत्र नुम् न भवति दीध्यत इत्यत्र। तो एवं एतस्य सूत्रस्य व्याख्यानं काशिकाकारेण अत्र विहितं। पश्यामस्तावत् वयं भाष्यग्रन्थं भाष्ये कीदृशः विचारः समागतः। भाष्ये तावत् उक्तमस्ति यत् जक्षित्यादिषु सप्तग्रहणं वेवित्यर्थम्। अत्र जक्षित्यादयः षट् इत्यस्थाने जक्षित्यादयः सप्त इति कथनीयम्। कथमत्र सप्त इति कथनीयम्? तेन जक्षं गृहीत्वा अन्ये षट् धातवः वेविंग पर्यन्ताः गृहीताः स्युः। एतदर्थम् अत्र षट् इति स्थाने सप्त ग्रहणं करणीयम्। जक्षित्यादिषु सप्त ग्रहणं करणीयम्। सप्त जक्षित्यादयः संज्ञकाः भवन्ति इति वक्तव्यम्। प्रश्नः भवति किमर्थं सप्त इति वदनीयम्? उच्यते वेवीत्यर्थम्। अर्थात् वेविंग इति धातोः रपि ग्रहणार्थम्। वेवीते अभ्यस्त संज्ञा यथा स्यात् वेव्यते
किंच भवति अत्र अभ्यस्तसंज्ञायां जातायाम् अभ्यस्तानामादिः इति आद्युदात्तत्वं भवति। अत्र आद्युदात्तता भवति। अन्यथा धातुस्वरेण ङित्वात् सार्वधातुकानुदात्तत्वे यणादेशे च अत्र उदात्तस्वरितोर्यण स्वरितोनुदात्तत्व इति सूत्रेण अत्र स्वरितत्वमेव स्यात्, उदात्तत्वं न स्यात् इति एवं रूपेण व्याख्याते। एतद्विषये अत्र विचारयन् कथयति, वार्तिकारः स कथयति अपरिगणनं वा गणान्तत्वात्, अर्थात् तत्र सप्तग्रहणस्य आवश्यकता एव नास्ति। कथमिति चेत् न वा अर्थपरिगणनेन, कथं परिगणनेन तत्र अर्थः नास्ति, प्रयोजनं नास्ति। अस्त्वागणन्तमभ्यस्तसंज्ञा, अर्थात् गणान्तं यावत् यावत् ये धातवः सन्ति तेषां समेषां तत्र अभ्यस्तसंज्ञा भवति। तर्हि इहापि प्राप्नोति आंशासु, आंगाशासु आंगपूर्वकाशासनुशिष्टौ धातोः प्राप्नुयात्। तर्हि अस्तु अभ्यस्तकार्याणि कस्मान्न भवन्ति, बहुद्रां तेषां वर्णनं। तर्हि अभ्यस्तकार्यं कथं भवति? भूयिष्ठानि कार्याणि परस्मैपदेषु आत्मनेपदी चायम्, अर्थात् यानि कार्याणि सन्ति तानि परस्मैपदेषु सन्ति। इयम् आंशास् धातु तत्र आशंसते इति रूपं भवति। तस्य आशंसायां सः धातु आत्मनेपदी वर्तते। तर्हि तस्य अभ्यस्तसंज्ञायाः किमपि प्रयोजनं तत्र नास्ति। उच्यते कथं नास्ति? स्वरविधानं तु प्रयोजनं भवितुमर्हेत्। अभ्यस्तानामादि इति सूत्रेण तत्र आत्युदात्तता स्यात्, तत् प्रयोजनं तु भवितुमर्हेत्। स्वरस्तर्हि प्राप्नोति। उच्यते यत्रापि अस्य आत्मनेपदेषु अभ्यस्तकार्यं स्वरः तत्रापि अनुदात्तेतः। यत्रापि अस्य आत्मनेपदेषु अभ्यस्तकार्यम् अर्थात् स्वरादिकार्यं वर्तते, अभ्यस्तकार्यं स्वरः, तत्रापि अनुदात्तेतः, अत्र अनुदात्तेतः भवति। अतः परं लसार्वधातुकम् अनुदात्तं भवति। एवं रूपेण इति सूत्रेण अत्र अनुदात्ते कृते नास्ति विशेषः स्वरविधाने, यतो यदा अनुदात्तता भवति लसार्वधातुकम् अनुदात्तम् इति सूत्रेण, तर्हि धातुस्वरः स्वयमेव उदात्तः भवति धातुस्वरेण। तर्हि पृथक्तया अभ्यस्तसंज्ञाबलात् किमपि कार्यम् अवशिष्टं नास्ति येन अभ्यस्तम् उद्दिश्य अत्र किमपि कार्यं स्यात्। तो लसार्वधातुकम् अनुदात्तं भवति इत्यनुदात्ते कृते नास्ति विशेषः धातुस्वरेण उदात्तत्वे सति अभ्यासस्वरेण वा। अग्रे उच्यते तर्हि शस्य धातुः वश्य धातुः, अत्र कश्चन दोषः आपद्येत। उच्यते शशि वशी एतौ धातौ छान्दसौ वर्तते। तो छन्दसि विषये किमपि स्वतः न कल्पनं भवति। कथमिति चेत् दृष्टानुविधयः छन्दसि भवन्ति। छन्दसि यादृशं कार्यं दृष्टं वर्तते तस्यैव परिकल्पना क्रियते, भिन्नस्य विषयस्य परिकल्पना न कर्तुं शक्यते। एवं चर्करीतम् अभ्यस्तसंज्ञमेव, चर्करीतम् अभ्यस्तसंज्ञमेव, तत्र किमपि अन्यत् कल्पनीयं नास्ति। नुङ् धातु यः वर्तते, नुगा तर्हि अस्तु तर्हि प्राप्नोति, अस्तु नुगा इत्यत्र प्राप्नोति अभ्याससंज्ञा। किन्तु पश्यन्तु तावत् तत्र अभ्यस्तसंज्ञायाः किमपि प्रयोजनं वर्तते न वा। वर्तते चेत् तर्हि अभ्याससंज्ञा तत्र कार्या, न वर्तते चेत् तर्हि अभ्याससंज्ञस्य प्रयोजनमेव नास्ति। अतएव उच्यते नुगास्तर्हि प्राप्नोति, अस्तु अभ्यस्तकार्याणि कस्मान्न भवन्ति, भूयिष्ठानि परस्मैपदेषु आत्मनेपदी चायम्। नुङ् धातुः आत्मनेपदी धातुः भवति। यत्र अभ्यस्तसंज्ञोद्देश्यकानि यानि कार्याणि तानि परस्मैपदेषु भवन्ति, न तु आत्मनेपदेषु। उच्यते चेत् स्वरः अत्र प्राप्नुयात्, तर्हि स्वरः तु प्रयोजनं भवितुमर्हति। अभ्यस्तानामादि सूत्रेण आद्युदात्तता स्यात्। उच्यते न, तदपि नास्ति। कथमिति चेत्
अनिङ्गोः इति प्रतिषेध विधान सामर्थ्यात् स्वरः न भविष्यति। अनिङ्गो इत्यनेन अत्र प्रतिषेधः स्यात्, तेन अत्र दाता न भवति मरति। तो एवं एतस्य विषय विचारः भवति। अग्रे तावत् उच्यते अथवा सप्तैव इमे धातवः पठ्यन्ते, अर्थात अत्र सप्तग्रहणस्य आवश्यकता न, सप्तैव एते धातवः सन्ति। जक्ष अभ्यसंज्ञा भवति इत्यादयः षट्, जक्ष इत्यादयः षट्, अर्थात जक्षम अतिरिच्य ये अन्ये षट् वर्तन्ते धातवः तेषां समेषां ग्रहणं भवति इति कृत्वा आहत्य ते सप्त भवन्ति। अतः पृथक्तया तत्र सप्तग्रहणस्य न किमपि प्रयोजनम्, अनया रीत्या एव सप्तानामपि धातूनां संज्ञा विषय ग्रहणं भवितुमर्हति। इत्येवं भाष्यकारः एतस्य सम्यक् व्याख्यानम् अत्र कृतवान्। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।